सर्वेभ्यो ब्राह्मणेभ्यो भागवतेभ्यो महाजनेभ्यो नमो नमः आचम्यां ॐ अच्युताय गोविन्दाय नमः सुन्दराणामुद्याः सपुत्रिकायाः ब्राह्मणीनामुद्याः कलशोदकेन पूजा द्रव्याणि संप्रोक्ष्य दैवमहागणाधिपतिं ध्यायेत् ॐ गणानां द्वागणपतिं महागणपतिं साङ्गं सायुधं सवाहनं शयक्ति पत्नी पुत्र प्रभावं महागणपतिम् आवाहयामि स्थापयामि पूजयामि असुनेते पुनरादयोहवाद्यं समर्पयामि ॐ हेरम्भाय नमः ॐ स्कन्दपौर्वाय नमः ॐ सर्वसिद्धिप्रदायकाय नमः महागणाधिपते नमः नानाविधपरिमळपत्रपुष्पाक्षतान् समर्पयामि ॐ वनस्पत्यर्भवेदेवानाङ्क्रापयामि साक्षात् प्रत्यक्षदीपान् दर्शयामि धूपदीपानन्तरं शुद्धान् आचमन्यान् समर्पयामि महागणाधिपताय नमः।
Rajanantram Shuddha Arminyam Samarpayami Namaskaromi Mukhidananda Bhagavan Om Tatparashaya Vidmahe Purushanaya Purushanendriya Pencung ke inti dari
అందరు ఇచ్చేసారా ఇంకేమన్నా ఏం లేదా ఈ